हव्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैषु शिवतमा शिवं बभूव ते धनुः शिवा शरव्याया तव तया रुद्रमृडया या ते रुद्र शिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशी या विशुं गिरिशन्तहस्ते विवर्षस्तवे शिवां गिरित्रतां कुरु माहिकं पुरुषं जगत् शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा सर्वमिज्जगदयक्ष्मगुं सुमना असत् अद्य वोचदति भक्ता प्रथमो दैव्योऽभिषक् अहीनुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्ररा सहस्रशो वैशागुं हेडयीमहे असव्यो वसर्पधिनीलग्रीवो विलोहितः उदैनं गोपादृशन्नदृशन्मृगाय उदैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे अधो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः। प्रमुचलन्वनस्त्वमुभयोराग्नियोर्जाम् याश्च ते हस्त इषवः पराता भगवो वप अवतत्यतनुस्त्वगुं सहस्राक्षशतेषु ते निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्यं धनुःकपर्दिनो विशल्यो बाणवागुं भुतान् अनेशन्नस्येषव आभुरस्य निषङ्गतिः या ते हेतिर्मेडुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्ममयक्ष्मया परिभुजाम्। नमस्ते अस्वायुधाय नातधाय धृष्णवे उभाभ्यामुदते नमो।